తాంబూలం పెట్టమ్మా ఇక్కడ నాకు परमेश्वरद्वारा वासवी कन्यका परमेश्वरी प्रतौलफलसिद्धिद्वारा वंशावृद्ध्यर्थमायुरारोग्यवर्धकासिद्धिर्थ वासवी कन्यका परमेश्वरी देवता प्रीत्यर्थं मध्ये मातृगणासुताशजलं शेषजलं विघ्नदासिद्ध्यर्थं महागणपतिपूजाञ्च प्रार्थनं च करिष्ये ओं वक्रतुण्डमः తెచ్చుకోవాలా वक्रतुण्डमहाकाय निर्विघ्नं कुरु मे देवा सर्वकार्येषु महागणपति ओं वासवी कन्यका परमेश्वर्यै नमः ओं चन्द्रां जन्मये लक्ष्मी महावहाध्यायामि तां महावहजातवेदो लक्ष्मीर्मनुपगामिने ऐं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं वाङ्महासं नसोक्तानः अक्षो चक्षुः कर्णयो श्रुतं बाहुवोर्बलं ऊरुवोरोजः अरिष्टा विश्वाण्यङ्गानि तनोः तनुवामे सह नमस्ते अस्तु मामाहि पुंसेः वेषुबिम्बेषु वासवी कन्यका परमेश्वरीं ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नमय सिंहासनं समर्पयामि हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ध्यायामि तां आवहजातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं विन्देहि नामश्वं पुरुषानहं नवरत्नमय सिंहासनं समर्पयामि एतावानस्य महिमा अधोज्जायां च पुरुषः मानोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे पादारविन्दयोः पाद्यं समर्पयामि पादारविन्दयोः पाद्यं समर्पयामि त्रिपादुतो वै पुरुषः पादोऽस्येहावपुनः ततो विश्ववैत्रामदौ शासनाशनेयवि हस्तयोः हरितं समर्पयामि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमतो पुनः मुखे आचमनं समर्पयामि कृपयामि स्नानम् आपोस्तामयोगोस्तानपूज्ये सनातन महेरणाय शक्यते योमशिवतमोदत्तस्य देहनः सुखदेव मातरः तस्माहरङ्गमामवो यस्याय लिङ्गतः सा भोजनयता जनः हिरण्यवर्णासुरपावकाः जातु जातः तस्य भोजासुरीन्द्रः अग्नय्यागद्बन्धदे विरोपात्तानः आवश्यद्दुष्टो न भवन्तो याता गङ्गायावरुणो यादिमध्ये तस्यामृते अवपश्यं जनानां मदच्युतजोयात्मावकाः तानः आवश्यद्दुष्टो न भवन्तो याता देवादिकृण्वन्ति भक्तं यान्तरिक्षे बहुधा भवन्ति राक्षसीं पयतो रथन्तिप्रात्तानः वहाचद्दुष्टो न भवन्तो शिवे नमः चक्षुषा पश्यतापस्शिवया तनुभोपस्पृशतो तत्वचन्ते सर्वागुमग्नेगुं रप्सुसदो हुवे गोमयिवच्चो बलमोजो निरत्तात् आवाहिता श्रीवासवी कन्यका परमेश्वर्यै नमः मलापकर्षणस्नानं समर्पयामि मलापकर्षणस्नानाभिषेकानन्तरं क्षीराभिषेके विनियोगः मलापकर्षणस्नानाभिषेकानन्तरं क्षीराभिषेके विनियोगः हिरण्यवर्णां महेरणाय चक्षुषे योमशिवतमोरतस्य वायुदेहनः सुखदेवमातरः तस्माहरङ्गमामवो यस्य क्षयाय जीवतः आभोजनयता जनः मलापकर्षणस्नानं समर्पयामि परपञ्चामृतदेवताभ्यो नमः यानादि समस्तोपचारपूजां समर्पयामि येषु क्षीरेषु सोममावाहयामि दध्नां वायुमावाहयामि आज्येन अग्निदेवतामावाहयामि मधुराम् अश्विनीदेवतामावाहयामि फलोदकेन रुद्रमावाहयामि स्थापयामि पूजयामि फलपञ्चामृतदेवताभ्यो नमः ध्यानादि सर्वोपचारपूजां समर्पयामि तदा क्षीराभिषेके विनियोगः ॐ नमः विश्वतस्तो भवत्रियं भवायस्य संगते क्षीरेण स्थापयामि ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं लादरेतो महावह तां महावहजातवेदो लक्ष्मीर्मनपगामिनीः यस्यां हिरण्यं विन्देयं रामत्वं पुरुषानहम् अश्वपूर्वामृतमध्यामस्विनः प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी विशदा तां सोऽस्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं भक्तां तर्पयन्तीं तस्मै स्थितां पद्मवदनां तामिहोपह्वये श्रियं चन्द्रां प्रभातां विसदा जलन्तीं श्रियं लोके
नितपसानुरन्तमायान्तरायाश्च वाक्या अलक्ष्मीः वैकुमान् देवतपत्येत्तिष्ठमणिनाथः प्रादुर्भूतोऽस्ति रात्रेऽस्मिन् वेत्तिमूर्तिं ददातु मे पुष्टिभासामलान् ज्येष्ठा अलक्ष्मीन्नाशयाम्यहम् अभूतिमतमुद्विञ्च सर्वाम्यन्मुखमे गृहाद गन्धद्वारान्दुरादर्शाम् नित्यपुष्टाङ्करेशमीम् ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम् मनसत्ता ममापोतिं वासः सत्यमसीमहे पशूनां रूपमन्नस्य मयश्रेष्ठयतां यशः कर्तमेन प्रजाभूता मयि सम्भवकर्तमा प्रियं वासय मे कुले मातरं पद्ममालिने आपस्रजन्तु स्निग्धाने चिक्लीतवसमे गृहे वितदेवीन्मातरं स्वयं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्वोऽश्वान् इन्द्रियं पुरुषानहम् ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गते आवाहित श्रीवासवी कन्यका परमेश्वर्यै नमः ॐ क्षीरस्नानं समर्पयामि पाला आवाहिता श्रीवासवी कन्यका परमेश्वर्यै नमः ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गते क्षीरस्नानं समर्पयामि क्षीरस्नानाभिषेकानन्तरं दिव्यधूपमाग्रापयामि ॐ वनस्पतिरसोत्पन्नो गन्धाधूपः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि धूपानन्तरम् आचमनं समर्पयामि साध्यं त्रिवत्सं युक्तं मनसा योजितं मया सत्यादीपं प्रयच्छामि देवाय परमात्मने त्राहिमान् नरकाद्घोरादीपज्योति नमोऽस्तुते प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं आवाहिता श्रीवासवी कन्यका परमेश्वर्यै नमः गोक्षीरस्नानाभिषेकानन्तरं मङ्गलनीराजनं दर्शयामि नीराजनानन्तरम् आचमनं समर्पयामि दिव्यपरिमलपत्रपुष्पाणि समर्पयामि रक्षां धारयामि नमस्करोमि ओम आपोहिष्ठामयो भुवस्थानभूञ्जे दधातन महेरणाय चक्षसे लोमशिवतमोरतस्तस्य वाजयदेहनः कुशतीरिव मातरः तस्मादरङ्गमाममो यस्य क्षयाय जिन्वताम् आभोजनयदाशनः फलशुद्धोदकस्नानं समर्पयामि दधिस्नानं च करिष्ये त्वं दधित्रावुन्नो अकारुषं विष्णोरस्य वाजिनः दधित्रावुन्नो अकारुषं विष्णोरस्य वाजिनः सुरभिधामहाभरणस्मरणायो गुंशितारिषद रत्नासपयामि वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलैवर మా పెరుగుతో చేయండి
धियो यो नः प्रचोदयात् यथा भावशः नारिकेलकदले द्राक्षाफलं निवेदयामि मध्ये मध्ये अमृतपानीयं हस्तप्रक्षालयामि पादप्रक्षालयामि मुखप्रक्षालयामि पुनराचमनं शुद्धाचमनं समर्पयामि नीराजनं च करिष्ये कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् देवाहवे कन्यका परमेश्वर्यै नमः दधिस्नानाभिषेकानन्तरं मङ्गलनीराजनं दर्शयामि नीराजनानन्तरमाचमनं समर्पयामि दिव्यपरिमलपुत्रपुष्पाणि समर्पयामि रक्षां धारयामि नमस्करोमि आवाहिष्ठामयो भूस्थानभूर्जे दधातनां महेरणाय चक्षुषे योगस्मिन्नमोनसस्त्यवारिदेहनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वत आभोजनयनाजनः दधिस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि गङ्गे च यमुने चैव गोदावरे सरस्वते नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु आवाहितां श्रीवासवी कन्यका परमेश्वर्यै नमः स्नानं समर्पयामि दधिस्नानाभिषेकानन्तरं त्वच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नपयामि ॐ शुक्रमसि ज्योतिरसि तेजोषि देवो वत्सवितोत्पुनात् त्वच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नपयामि आज्यस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि आज्यस्नानं समर्पयामि आज्यस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि आपोहिष्ठामयो भुवस्थानभूर्जे दधातन महेरणाय चक्षसे योगस्यवतमोरस्तस्य पादयदेहनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वत आभोजनयता तेर्वेण् मधुवातारुणायते मधुक्षरन्ति सिन्धवः माद्वीर्नः सन्तोषधीः मधुनक्षमुदोषसि मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु नक्षिता मधुमान्द्र वनस्पतिर्मधुमागुमस्तु सूर्यः माद्वेर्गावो भवन्तु नः मधुना स्नपयामि मधुस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि मधुस्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि समर्पयामि शुद्धोदकस्नानं समर्पयामि पाल्लो वेसेद्रा इंत पाल्लो वेसेस्तानु तेननि अंत शुद्धोदकस्नानं च करिष्ये अरटिपंड्लेदि चक्कर स्वादुपवस्य दिव्याय जन्मने स्वादुरिन्द्राय सहवेदुनाम्नेः स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम्मदाभ्यः ॐ स्वादुपवस्य दिव्याय जन्मने स्वादुरिन्द्राय सहवेदुनाम्नेः स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम्मदाभ्यः शर्करास्नानं समर्पयामि शर्करास्नानाभिषेकानन्तरं शुद्धोदकस्नानं समर्पयामि या फलनीर्या अमाना पुष्पाय अच्च पुष्पीः बृहस्पतिप्रसूतास्तानं नीचन्तमसः फलोदकस्नानं च करिष्ये ॐ अपैतमृत्युरमृतं न आगम्यं अभयं कृणोतु पर्णं वनस्पतिषडयापिल पर्णं वनस्पतिर्वाभिनस्येतान्नश्च जेपदेः परं मृत्यो अनुपरे हिवन्तां यस्तेष्व इतरो देवयानातो चक्षुष्मते शृण्वते ते ब्रवीमिमान प्रजापतिर्निशोमोतवीरान् वातं प्राणं मनसान्वारभामहे प्रजापतिं यो भुवनस्य गोपाः स नो मृत्योस्त्रायतां पात्वगुम्भसोऽख्यो जीव जरामसीमहि अमुत्रभूयादधियद्यमस्य बृहस्पते अभिषस्तेरमुञ्चः प्रत्योहुतामश्विना मृत्युमस्माद्देवानामग्ने विषजाशतीभिः हरिगुं हरन्तमनुयन्तदेव इवన్నీ లోపలికేనా
సుమదేనా బ్రహ్మస్వరూపమనుమేదమాధ్యాయనం శల్కైరగ్నిమిందాన ఉభౌ లోకౌ సనేమహం ఉభయో లోకయో మృత్యాదిమృత్యుంజరామ్యహం మాచిదో మృత్యో మామే బలం విగృహో మా ప్రమోషేః ప్రజాం మామే దీర్ఘాయురుర్దశత్వకం తాహవిషాయజామ మానోః పుంసే జాతవేదో గామశ్వం పురుషం జగదో అవిభ్రదగ్రాగహే శ్రియామ పరిపాదయ తత్పురుష ఓం హిరణ్యాం హరిణీం సువర్ణరజతస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మహావహ తాం మహావహ జాతవేదో లక్ష్మీర్మనభగామినేం యస్యాం హిరణ్యం విందేయం గామశ్వం పురుషానహం అశ్వపూర్వామృతమధ్యామస్తినాద ప్రబోధినీం ప్రియం దేవీముపహ్వయే శ్రీర్మా దేవీషతాం तां जोस्मितां हिरण्यप्राकारामाग्रां ज्वलन्तीं तप्तां तप्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा श्रीं श्रीं लोके देवतिष्ठामकाराम् गुग्गुलं धूपं सुगन्धिं मनोहरम् अखिलाभृतसमरूपं लोकोऽयं प्रतिगृह्यताम् బంగ్లాదేశ్ బయటకు పోయింది నీకు वासवी माता की जय जय माता वासवी माता जय जय माता वासवी माता जय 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 माता वासवी माता जय जय माता वासवी माता वासवी माता की जय श्रीमद् रमारमण गोविंदा गोविंदा पार्वती అక్కడ బయట కూర్చో ఓం హిరణ్యవర్ణాం హరిణీం సువర్ణరజతస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో తాం మహావహ జాతవేదో లక్ష్మీం మనపగామినేం యస్యాం హిరణ్యం దేయం గామశ్వం పురుషానహం అశ్వపూర్వామృతమధ్యామస్తినాద ప్రబోధినేం ప్రియం దేవీముపహ్వయే శ్రీర్మా దేవీ జనాం తాం ప్రోస్మితాం హిరణ్యప్రాకారామాఢ్యాం జ్వలంతీం పుష్టాం తప్పయంతీం పద్మే స్మితాం పద్మవర్ణాం तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा जलन्तीं प्रियं लोके देवयुक्तामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेणस्य तां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोरविमः तस्य फलानि तपसानुदन्तमायां वाक्या अलक्ष्मीः वै तुमान् देवजगत्कीर्तित्वमनिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुद्रिं ददातु मे शुक्तिपासामलाञ्जेष्टाम् अलक्ष्मीन्नाशयाम्यहम् अभूतिमसमुद्दिन्ता सर्वान् निर्नुद मे गृहात् तन्तद्वारान्दुरादर्शां नित्यपुष्टाङ्करीशनीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियं मनसक्ता ममाकोतिं वाचः सत्यमसीमः पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम प्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तस्निग्धाने चित्तीतमसमे गृहे नितदेवीन्मातरं स्वयं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं ఏమ్మా ఏమ్మా పసుపు కుంకుమంతా లోపల వేసేదానికిలే
हरिद्रोदकस्नानं समर्पयामि जातवेदसे सुनवामसोमराति यतो निदः दिवेदः समस्तदुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः कुङ्कुमोदकस्नानं समर्पयामि फलपञ्चामृतस्नानाभिषेकानन्तरम् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गरामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां स्वां त्रैलोक्यकुटुम्बिनीं सरसिजा वन्दे मुकुन्दप्रियाम् आवाहित श्रीवासवी कन्यका परमेश्वर्यै नमः सप्तवाय सपरिवाराय देवताभ्यो नमः महाभिषेकानन्तरम् ओम मनस्पतिर्नमो वेदाभ्यन्तमनः सर्वदेवानां धूपो यंत्रदिपुष्पदां धूमाग्रापयामि धूपानन्तरं मा शुद्धोदकं చేసి హారతిచేయండమ్మా పన్నీరు యముకే చేసి హారతిచేయండి ఓం యదార్థం దివస్తం యత్తం మన్యనాయోజితం మయా శుభానందం దీపం కైలో భక్తినిరావహం భక్త్యా దీపం ప్రయచ్ఛామి దేవా नान्यपन्था अयनाय विद्यते आवाहित श्रीवासवी कन्यका परमेश्वर्यै नमः महाभिषेकानन्तरं मंगलनीराजनं करिष्यामि 5 నిమిషాల్లో రెడీ చేయాలమ్మా చీర కట్టేయడానికి చెట్టు పక్కన పెట్టేసి నాగరాజు ఇబ్బంది చూసుకోవడం కూర్చోమ్మా ఆచమనం చేయమ్మా అయ్యమ్మా ఏం తక్కువనే ఉన్నారు జనాలు ఈసారి ఏమైనా పెళ్ళిళ్ళు ఉన్నాయా పెళ్ళిళ్ళలో ఉపనయనాలో గృహప్రవేశాలో ఇచ్చండి నాగరాజు ఎవరప్ప సేవా जय
దాంట్లో పాటు వాసన ఉండకు మంగళారతి కానీ తర్వాత ఇద్దుమో వాళ్ళ అట్లాంటి మాట్లాడదు అది కదులుతూ ఉంది నూనెలో అట్లా అమ్మా అగ్నిర్నపాతపుత్రికాః నక్షత్రం దైవమింద్రియం ఇదమాసాక్షరం అభిరామోదన యస్య భారతమయో యజ్ఞేతవః యస్యేమాన్ భావనాః తస్మాభిః సంవదానః तामग्निवर्णां तपसा ज्वलन्ते वैरोचनें कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् महादेव्यै च विद्महे कुसुमपुत्रे च धीमहि तन्नो वासवे प्रचोदयात् आवाहित श्रीवासवी कन्यका परमेश्वर्यै नमः प्रामाध्यानिककालदीपाराधनेन वेदोक्तमन्त्रपुष्पं समर्पयामि देवदेवोत्तमस्य देवता सार्वभौमस्य अखिलाण्डकोटि ब्रह्माण्डनायके आवाहित श्रीवासवी कन्यका परमेश्वरी देवता प्रीत्यर्थं प्राग्द्वारे ऋग्वेद प्रिया ऋग्वेद सेवा मम धारय अग्निमेले पुरोहितं यज्ञस्य देव मृत्युजं होता आनमृतदातमं हरि ओं स्वस्ति देवदेवोत्तमस्य देवता सार्वभौमे अखिलाण्डकोटि ब्रह्माण्डनायके आवाहित श्रीवासवी कन्यका परमेश्वरी देवता प्रीत्यर्थं दक्षिणद्वारे यजुर्वेद प्रिया यजुर्वेद सेवा मम धारय ओं रुचेत्वा वायवस्त देवावस्तभिता प्रार्पय दुश्रेष्ठतमाय कर्मणे हरि ओं स्वस्ति देवदेवोत्तमस्य देवता सार्वभौमस्य अखिलाण्डकोटि ब्रह्माण्डनायके आवाहित श्रीवासवी कन्यका परमेश्वरी देवता प्रीत्यर्थं पश्चिमद्वारे अथाम वेद प्रिया सामवेद सेवा मुधारय अग्नायाहि वेदये गृणानो हव्यदातये इहोता सत्यपरिषे हरि ओं स्वस्ति देवदेवोत्तमस्य देवता सार्वभौमे अखिलाण्डकोटि ब्रह्माण्डनायके आवाहित श्रीवासवी कन्यका परमेश्वरी देवता प्रीत्यर्थं उत्तरद्वारे अथर्वणवेद प्रिया धर्मण सेवा मुधारय ओं भद्रं कर्णेभिः देवाः भद्रं पश्येमाक्षभिर्यजत्राः तिरैरङ्गैः स्तुष्टुवांशस्तनोभिः यशेम देवहितं यदायुः हरि ओं स्वस्ति देवदेवोत्तमस्य देवता सार्वभौमे अखिलाण्डकोटि ब्रह्माण्डनायके आवाहित श्रीवासवी कन्यका परमेश्वरी देवता प्रीत्यर्थं उपजत्सेव परिवट सेवा मुधारय ओं सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओं शान्तिः हरि ओं स्वस्ति देवदेवोत्तमस्य देवता सार्वभौमे अखिलाण्डकोटि ब्रह्माण्डनायके स्वस्ति पत्रार्थ सफलान्तोन्मुण्डवन्तु तथास्तु अस्मिन् दिवसे आचरित महाभिषेकपूर्वक श्रीसूक्ताभिषेकपूर्वक श्रीवासवी कन्यका परमेश्वरी देवता
देवता प्रीत्यर्थमाचरित पूजां तत्सर्वं श्री वासवी कन्यका परमेश्वरी परतो भूत्वा दिनदे आलयाभिवृद्धि महान्तोऽनुकुण्वन्तो तथास्तु अस्मिन् दिवसे आगमित समस्त भक्तजनानां च अस्मिन् पुरे समस्त वैश्य बान्धवानां च श्री वासवी कन्यका परमेश्वरी देवता प्रसाद बल सिद्धि द्वारा सकल कार्य मनोभीष्ट प्रसिद्ध महान्तोऽनुकुण्वन्तो तथास्तु स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिमहेशाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकान् समस्ताः सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु समस्त सन्मङ्गलानि भवन्तु अत उत्तरमङ्गलनीराजनं च करिष्ये ఇప్పుడేంటమ్మా అది గంటే पद्मभूषणी सत्प्रभावती पद्मभूषणी सत्प्रभावती पेनुगंडा देवी पगडाल हारती मुद्रा हारती पगडाल हारती वासवांगली वैडूर्य हारती मुद्रा हारती पगडाल नमस्कार वासवी माता की जय, नगरेश्वर स्वामी की जय। पदे पदे पापोहं पापसम्मानं परमात्मा पापसम्भवान्त्राणं कृपया देवा शरणवत्सल नमस्कारान् समर्पयामि। यच्छन्दसामृषभो विश्वरूपः चन्द्रोऽभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया